हिमद्रीललाटे पदे चैव सिन्धु प्रियं भारतं तत् सदा पूजनीयं धनानां निधानं धरायां प्रधानम् इदं जीवलोके न देवलोकतुल्यम् अनेके प्रदेशा अनेके च वेशा अनेकानि रूपाणि भाषानेका वयं भारतीयाः स्वभूमिं नमामः प्रियं भारतं तत् सदा पूजनीयं प्रियं भारतं तत् सदा दर्शनीयम् अनेके प्रदेशा अनेके वनाश्च अनेकानि वृद्धा अनेकानि वृक्षा वयं स्वभूमिं प्रणमायं करोमि नमामि शमीशान देवलोकतुल्यं वयं भारतीयाः देवलोकतुल्यं। धन्यवाद।